अथ शनैश्चरस्तोत्रम्। अस्य श्रीशनैश्चरस्तोत्रस्य दशरथऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चरप्रीतयर्थजपे विनियोगः। दशरथोवाच कोनोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडयन्ति सर्वे विसंस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गः पीडयन्ति सर्वे विसंस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीडयन्ति सर्वे विसंस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैमांसगुणान्नदानैः लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैः निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्पृष्टा स्वयंभूर्वनत्रयस्य त्राता हरिषो हरते पिनाकी एकस्त्रीधारिं यजुःसाममूर्तिः तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोनस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चर स्तोत्रं सम्पूर्णम्।